श्रीकृष्णाष्टोत्तरशतनामस्तोत्रम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासि गदाशङ्खाद्युदायुधः देवकीनन्दनश्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यः समप्रभः इळापतिः परञ्ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामज्जनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्तः सञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जाकृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूरमल्लयुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालः शिरश्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बहिर्बर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्यरञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तगोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्पर
परः। एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम्। कृष्णनामामृतं नाम परमानन्ददायकम्। अत्युपद्रवदोषघ्नम् परमायुष्यवर्धनम्। श्रीकृष्णद्वादशनामस्तोत्रम्। श्रीकृष्ण उवाच किं ते नाम सहस्रेण विज्ञातेन तवार्जुन तानि नामानि विज्ञाय नरः पापैः प्रमुच्यते। प्रथमे तु हरिं विद्यात् द्वितीयं केशवं तथा तृतीयं पद्मनाभं च चतुर्थं वामनं स्मरेत्। पञ्चमं वेदगर्भं च षष्ठं च मधुसूदनम् सप्तमं वासुदेवं च वराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं हि जनार्दनम् कृष्णमेकादशं विद्यात् द्वादशं श्रीधरं तथा द्वादशैतानि नामानि विष्णुप्रोक्तान्यनेकशः सायं प्रातः पठेन्नित्यम् तस्य पुण्यफलं शृणु। चान्द्रायणः सहस्राणि कन्यादानशतानि च अश्वमेधसहस्राणि फलं प्राप्नोत्यसंशयः। अमायां पौर्णमास्यां च द्वादश्यां तु विशेषतः प्रातःकाले पठेन्नित्यम् सर्वपापैः प्रमुच्यते। श्रीकृष्णद्वादशनामस्तोत्रम्। श्रीकृष्ण उवाच किं ते नाम सहस्रेण विज्ञातेन तवार्जुन तानि नामानि विज्ञाय नरः पापैः प्रमुच्यते। प्रथमे तु हरिं विद्यात् द्वितीयं केशवं तथा तृतीयं पद्मनाभं च चतुर्थं वामनं स्मरेत्। पञ्चमं वेदगर्भं च षष्ठं च मधुसूदनम् सप्तमं वासुदेवं च वराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं हि जनार्दनम् कृष्णमेकादशं विद्यात् द्वादशं श्रीधरं तथा द्वादशैतानि नामानि विष्णुप्रोक्तान्यनेकशः सायं प्रातः पठेन्नित्यम् तस्य पुण्यफलं शृणु। चान्द्रायणः सहस्राणि कन्यादानशतानि च अश्वमेधसहस्राणि फलं प्राप्नोत्यसंशयः। अमायां पौर्णमास्यां च द्वादश्यां तु विशेषतः प्रातःकाले पठेन्नित्यम् सर्वपापैः प्रमुच्यते।